नद्याम् अमरमण्डले तुरङ्गे खण्डने वायुशयने गमनोद्यमे प्रतापे च प्रसादे च चन्द्रिकायां घनातवे कवाटपाटने सप्तविभक्त्यर्थे तरङ्गके वीथि प्रवेशभावेऽपि समद्वे च अङ्गराङ्गके आत्मा ते शपथे चापि तूष्णीं भावनिदर्शनं तालपत्रे च केते च द्रव्यादिस्पर्शने ततः आशीर्वादक्रियायां च नृपश्रेष्ठस्य भावने तत्र तत्रैति वचने सिन्धौ च सुकृतिक्रमे सम्बोधने पुरोगेऽपि खड्गरूपस्य धारणे मासे संवत्सरे वर्षदिने सम्मार्जने ततः एवमध्येषु युज्यन्ते पताकहस्तभावनाः त्रिपताकहस्तविनियोगः महुरे वृक्षभावेति वर्ज्रे तत्तरवासवे केतकी कुसुमे दीपे वह्ने ज्वाला विजृम्भणे कपोले पत्रलेखायां बाणाते परिवर्तिते युज्यते त्रिपताकोऽयं कथितो भरतोत्तमे अर्धपताकहस्तविनियोगः पल्लवे फलके तीरे उभयोरिति वाचके कर्कचे चुलिकायां च ध्वजे गोपुरशृङ्गयोः युज्यते अर्धपताकोऽयं तत्कर्मप्रयोगके कर्तरीमुखहस्तविनियोगः श्रीपुंसयोस्तु विश्लेषे विपर्यासपदेऽपि वा लुण्ठने नयनां ते च स्मरणे वेदभावने विद्युद्गते एकशय्या विरहे पठने तथा लतायां युज्यते यस्तु सकलकर्तरीमुखः मयूरहस्तविनियोगः मयूरास्य लतायां च शकुने वमने ततः अलकस्यापनयने वराततिलकेषु च नेत्रस्योदकनिक्षेपे नद्युदकस्य निक्षेपे शास्त्रवादे प्रसिद्धके एवमध्येषु युज्यन्ते मयूरकरभावनाः अर्धचन्द्रहस्तविनियोगः चन्द्रे कृष्णाष्टमी भाजी गलहस्तातकेऽपि च मल्लायुते देवतानामभिषेचनकर्मणि भुक्पात्रे च उद्भवे कट्यां चिन्तयाम् आत्मवाचके ध्याने च प्रार्थने चापि अङ्गानां स्पर्शने ततः प्राकृतानां नमस्करे अर्धचन्द्रो नियुज्यते अर्धहस्तविनियोगः विषाद्याममृतं पानेषु प्रचण्डपवनेऽपि च शुकतुण्डहस्तविनियोगः बाणप्रयोगे च कुन्तराते अलयस्य स्मृतिकर्मणि मर्मुकट्यां उग्रभावेषु शुकतुण्डो नियुज्यते मुष्टिहस्तविनियोगः स्थिरे कचग्रहे धार्य वस्तुदीनांशधारणे मल्लानां युद्धभावेषु मुष्टिहस्तानां